अत पञ्चमोऽध्यायः कर्मसंन्यासयोगः अर्जुन उवाच संज्ञासत्कर्मणा कृष्ण उरञ्जोधं च शंसी इच्चेरेतयोरेकं तन्निदोषु श्रीभगवानुवाच संज्ञासत्कर्मयोगश्च

मन्दिरपण्डिताः एकमत्यासितः सम्यक् उभयोविन्दते बलं यत्कोपि प्राप्यते स्थानं तद्योगैरपि गम्यते एकं सम्यं च योगं च यत्तत्यजित पश्यति संन्यासस्तु महाहावो दुःखमातु न योगतः योगयुक्तो दुनिर्ब्रह्म नजिरेणाधिगच्छति यो

ब्रह्मञ्जादाय कर्माणि षङ्कं चातशुद्धये ॐ तस् इति श्रीभद्भगवद्गीतासु उषस्सु ब्रह्मविद्याया योगशास्ते श्रीकृष्णार्जुनसंवादे कर्मसंन्यासयोगो नाम पञ्चमोध्यायः अर्गिवों श्रीगुरुदो नमः अर्गिवोम् अथ पञ्चमोऽध्यायः कर्मसंन्यासयोधः अर्जुनो वास संन्यासकर्मणा कृष्ण उरञ्जोदन्तशंसी तन्नी दोय यत्तेतयोरेकं तन्निदोषु निश्चितं श्रीभगवानुवाच संज्ञासः कर्मयोगश्च निस्तेयशकराकुभौ कर्म योगो विशिष्यते नेय ज्ञेयः योडत्वे योगत्वे सिरकान्तती नैर्भं महाहावो मन्दात्ममुच्यते साङ्ख्ययोगौ बृहद्बालाः प्रबलन्दिरपण्डिताः एकमत्यासित सम्यक् उभयोविन्दते बलं यत्कं ते स्थालं तद्योगैरपि गम्यते एकं साम्यं च योगं च पश्यति संन्यासस्पुमा हा हा बो चुक्कमा तो न योगा ता है योगयुतो जुने ब्रह्मा नजीरे विजितात्मा जी, जी सर्वभूतात्मा भूतात्मा और बन्ने जी दंगित्ये नहीं